व्रजेश्वरः शौरिवचो निशम्य समाव्रजन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित्पदार्थं शरणं गतस्त्वां निशम्य कोऽपि वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुटारकृत्तम् त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूम शङ्कामधादागरवः किमेष किं चान्दनो गौगुलवोऽथ वेति मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन् वल्लवतल्लजेभ्यस्त्वं पूतनाम् आतनुथा सुगन्धिम् चित्रं पिशाच्यानहतः कुमारश्चित्रं पुरैवाकतिशौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेऽन्यमाङ्क्षीत् दिने दिने तप्रतिवृद्धलक्ष्मीरक्षीणमाङ्गल्य शतो व्रजोऽयं भवन्निवासादयि प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपः समितकथा सङ्कुलिता कमन्यम् वृत्तेषु कृत्येषु भवन्निरीक्षा समागता प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिस्मितं कृतं मां प्रतिवत्सकेन ये हेहि माम् इत्युपसार्य पाणि त्वयीश किं किं न कृतं वधूभिः भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालं विलोलम्बतुलामलासीः निपाययन्ती स्तनम् अङ्कगं त्वां विलोकयन्ती वदनं हसन्ति दशायशोदा कथमान्न भेजे सतादृशः पाहि हरे गदान्माम्।